श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। अथ श्रीमद्भागवते द्वितीयस्कन्धे पञ्चमोऽध्यायः। नारद उवाच देवदेव नमस्तेस्तु भूतभावनपूर्वज तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनम्। नारद उवाच देवदेव नमस्तेस्तु भूतभावनपूर्वज तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनम्। यद्रूपं यदधिष्ठानं यतः सृष्टमिदं प्रभो यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः। सर्वं ह्येतद् भवान् वेद भूतभव्यभवत् प्रभुः करामलकवत् विश्वं विज्ञानावसितं तव। यद्विज्ञानो यदाधारः यत्परस्त्वं यदात्मकः एकसृजसि भूतानि भूतैरेवात्ममायया आत्मन् भावयसे तानि न पराभावयन् स्वयं आत्मशक्तिम् अवष्टभ्य ऊर्णनाभिरिवाक्लमः। नाहं वेद परं ह्यस्मिन् नापरं न समं विभो नामरूपगुणैर्भाव्यं सदसत् किञ्चिदन्यतः। स भवान् अचरद्घोरं यत्तपः सुसमाहितः तेन खेदयसे नस्त्वं पराशङ्कां प्रयच्छसि। एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर विजानीहि यथैवेदम् अहं बुद्धेऽनुशासितः। ब्रह्मोवाच सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितं यदहं चोदितः सौम्य भगवद्वीर्यदर्शने नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः अविज्ञाय परं मत्तः एतावत् त्वं यतो हि मे येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहं। यथार्कोऽग्निर्यथा सोमः यथर्क्षग्रहतारकाः तस्मै नमो भगवते वासुदेवाय धीमहि। यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुं विलज्जमानया यस्य स्थातुमीक्षापथे मुया विमोहिता विगच्छन्ते ममाहमिति दुर्धियः। द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासुदेवात् परो ब्रह्मन् न चान्योऽर्थोऽस्ति तत्त्वतः। नारायणपरा वेदा देवा नारायणाङ्गजाः नारायणपरा लोका नारायणपरामखाः नारायणपरो योगः नारायणपरं तपः नारायणपरं ज्ञानं नारायणपरा गतिः। तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः सृज्यं सृजामि सृष्टोऽहम् ईक्षयैवाभिचोदितः। सत्त्वं रजस्तम इति निर्गुणस्य गुणास्त्रयः स्थितिसर्गनिरोधेषु गृहीता मायया विभोः। कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः। स एष भगवान् लिङ्गैः त्रिभिरेभिरथोक्षजः स्वलक्षितगतिर्ब्रह्मन् सर्वेषां मम चेश्वरः। कालं कर्म स्वभावं च मायेशो मायया स्वया आत्मन् यदृच्छया प्राप्तं विबुभूषुरुपाददे। कालात् गुणव्यतिकरः परिणामस्वभावतः कर्मणो जन्म महतः पुरुषाधिष्ठिताद् अभूत् महतस्तु विकुर्वाणाद् रजः सत्त्वोपबृंहितात् तमप्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः। सोऽहङ्कार इति प्रोक्तः विकुर्वन् समभूत् त्रिधा वैकारिकस्तैजसश्च तामसश्चेति यद्भिदा। द्रव्यशक्तिक्रियाशक्तिः ज्ञानशक्तिरिति प्रभो तामसादभिभूतादेः विकुर्वाणादभून्नभः। तस्य मात्रा गुणशब्दः लिङ्गं यत् द्रष्टृदृश्ययोः
नभसोऽथ विकुर्वाणाद् अभूत्स्पर्शगुणोऽनिलः परान्वयात् शब्दवांश्च प्राणवोजःसहो बलं वायोरपि विकुर्वाणात् कालकर्मस्वभावतः उदपद्यत तेजो वै रूपवत् स्पर्शशब्दवत् तेजसस्तु विकुर्वाणाद् आसीदम्भोरसात्मकं रूपवत् स्पर्शवच्चाम्भो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणाद् अम्भसो गन्धवानभूत् परान्वयात् रसस्पर्श शब्दरूपगुणान्वितः वैकारिकान् मनोजज्ञे देवा वैकारिकादश दिग्वातार्कप्रचेतोष्वि वह्नीन्द्रोपेन्द्रमित्रकाः तैजसात्तु विकुर्वाणाद् इन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिः बुद्धिः प्राणश्च तैजसौ श्रोत्रं त्वघ्राणदृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः यदैते असङ्गदा भावाः भूतेन्द्रियमनोगुणाः यदायतननिर्माणे न शेकुर्ब्रह्मवित्तमा तदा संहत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय चोभयं ससृजुर्ह्यदः वर्षपूगसहस्रान्ते तदण्डमुदकेशयं कालकर्मस्वभावस्थो जीवो जीवमजीवयत् स एव पुरुषस्तस्माद् अण्डं निर्भिद्य निर्गतः सहस्रोर्वङ्घ्रिबाह्वक्षः सहस्राननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरथः सप्त सप्तोर्ध्वं जघनादिभिः पुरुषस्य मुखं ब्रह्म क्षत्रमेतस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः हृदा स्वर्लोक उरसा महर्लोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकस्तनद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्यां चातलं क्लिप्तं ऊरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलं महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलतः इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्ध्ना इति वा लोककल्पना भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्ध्ना इति वा लोककल्पना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पञ्चमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।